दाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् महागणाधिपतये नमः तवपादारविन्दयोः वेदोक्तसुवर्णदिव्य मन्त्रपुष्पाञ्जलिं समर्पयामि सर्व अपराध नमस्कारान् समर्पयामि मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणनायका यत्पूजितं मया देव परिपूर्णं तदस्तु मे अनया ध्यानवाहनाजोड़ भगवान् श्री महागणाधीश्वर अर्पणमस्तु बोल गजानन भगवान की जय सर हेळिಕೊಳ್ಳಿ सर वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्व कार्येषु सर्वदा लक्ष्मी प्रदाता विघ्न अधिपतिं गणपतिं भजामि सूर्य देव नमस्कारः संकल्पं सिद्धये अहं भजामि भजामि पूर्वचरिता एवं गुणा विशेषेण विशिष्टायां श्री गोविंद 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 अद्य श्री भगवतः महापुरुषस्य विष्णुवराज्ञया प्रवर्तमानस्य आद्य ब्रह्मणाः द्वितीयप्रहार्थे श्रीहरिश्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे श्रीकृष्णा गोदावरीमध्यप्रदेशे स्वामी सन्निधौ अस्मिन् वर्तमान व्यावहारिकचान्द्रमानेन प्रभवातिसंवत्सराणां मध्ये स्वस्ति श्री पराभवनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ अधिकज्येष्ठमासे शुक्लपक्षे पंचम्यां वासरः वासरस्तु अद्य भौमवासरयुक्तायां शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियः पदेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य आदिमध्यान्तरहितस्य अकार उकार मकार स्वरूपस्य लक्ष्मीनारायणस्वामी देवता अनुग्रह प्रीत्यर्थौ यजमानस्य गोत्रोद्भवस्य चरकरूल गोत्रोद्भवस्यायां वेंकटनारायण कोनंटी नामधेश्यायां धर्मपत्न्याः निशा वेंकटनामधेश्यायां कोनंटी नामधेश्यायां काशी वेंकटनामधेश्यायां सिद्धार्थ वेंकटनामधेश्यायां नक्यनारायणम्मा नाम्याः एतेषां संपूर्ण समस्तसा कुटुंबानां क्षेमस्थैर्य विजय वीर्य अभय आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थौ कुलिबाबजी नाम्या नाम्या सुकुटुम्बश्चाद्दर्दवडिवलोश्च चिरञ्जीवी नाम्या दर्दवडिवलगोत्रोश्च भुवन कल्याण नाम्या सुकुटुम्बश्च सपरिवारश्च च పైకి వచ్చేయండి సార్ సమయం అవుతుంది వచ్చేయండి చిరంజీవి గారు ఆటోమేటిక్ ఎన్నిక జరగమని చెప్తాడు ముందే జరిగితే మనం బాగుంటుంది ఓకే ఇంకనే జరగని నా కండోలు జరిపి ఇంకెన్ని జరపను नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवजुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोद्भवां